शिवाय नमस्कार बुधप्रदूष व्रताच्या निमित्ताने शिवस्तुतीचा पाठ अवश्य करावा चला श्रवण करूया。」नमस्ते भक्तमन्दार नमस्ते वृषभध्वज भक्त नमस्ते नाथ नमस्ते भस्मभूषण नमस्ते प्रमथाधीश नमस्ते, नमस्ते चंद्रशेखर नमस्ते करुणासिन्धो नमस्ते भक्तवत्सल नमस्ते व्याघ्रचर्माङ्ग नमस्ते शेषभूषण नमस्ते गृहस्ताय नमस्ते शूलपाणये नमस्ते कालकालाय नमस्ते त्रिपुरान्तक नमस्ते पुण्यरूपाय नमस्ते यज्ञरूपिणे नमस्ते ज्ञानवृत्ताय नमस्ते वृत्तिरूपिणे नमस्ते वीरभद्राय भद्ररूपाय ते नमः नमस्ते भद्रकाराय नमस्ते भद्रद प्रभो नमस्ते परमोत्कृष्ट परब्रह्मन् नमस्तु ते नमस्ते निर्गुणामेय नमस्ते सुगुणप्रभो नमस्ते सर्वदेवेश नमस्ते सर्वपालक नमस्ते सर्ववन्देश नमस्ते सर्वपूजित नमस्ते गिरिरूपाय नमस्ते वनरूपिणे गिरि नमस्ते, नमस्ते सर्वरूपाय पार्वतीशायते नमः लिङ्गरूप नमस्ते नमस्ते लिङ्गपूजिते